शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्वत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनमुपयामि गुरुमुनीनां मूगं करोति वाजालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम भूतैर्महर्भिर्य इमा पुरो विभु निर्माय चेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वचांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं ते भगवद्दूता यमदूताभिभाषितम् उपधार्या दतान् राजन् प्रत्याहुर्नयकोविदाः विष्णुदूता ऊचुः अहो कष्टं धर्मदृशाम् अधर्मस्पृशदे सभां यत्रा दण्ड्येष्वपापेषु दण्डो यैर्द्रियते व्यथा प्रजानां पितरो ये च शास्तारः साधवः समाकां यदि स्त्यासेषु वैषम्यं कम्यान्ति शरणं प्रजाकां यद्यदाचरदिश्येयर् इति नारदः सत्तदिहते स यत्प्रमाणं कुरुते लोकस्तदनुवर्ते यस्याङ्गे शिर आधाय लोकस्वविधि निर्वृतः स्वयं धर्मम् अधर्मं वा न हि वेद यथा पशुः स कथं न्यर्पितात्मानं कृतं मैत्रम् अचेतनं विश्रम्भणीयो भूतानां सङ्घृणो दोग्धुमर्हति अयं हि कृतनिर्वेशो जन्मकोड्यं हसामपि यद्व्याजकारविवशो नाम स्वस्त्ययनं हरेः एदेनैव ख्यनोखान्यो कृतं साधक निष्कृतं यदा नारायणायेदि जगादच्चतुरक्षरम् स्तेन सुरापो मित्रदृक् ब्रह्मः गुरुतल्पगः स्त्रीराजपितृगो हन्त ये च पादकिनो परे सर्वेषामप्यघवाताम् इदमेवं सुनिष्कृतं नाम व्याकरणं विष्णोः यदस्तद्विषयामतिः न निष्कृतैरुदितैर्ब्रह्मवादिभिः तदा विशुद्ध्यत्यघवान् पृथाभिः यदा हरेर्नावपदैरुहादृतैः तद् उत्तमश्लोकगुणोपलम्बकं नैकान्तिकं तद्धिकृतेऽपि निष्कृते मनः पुनर्धावति चेदसत्पदे तल्कर्म निर्हारम् अभीप्सदां हरेः गुणानुवादः खलु सत्त्वभावनक अथैनं मापयन यदा कृदाशेषाख निष्कृतं यदसौ भगवन्नाम म्रियमाणः समग्रहीत् साङ्केत्यं परिहास्यं वा स्तोभं हेळनमेव वा वैकुण्ठनाम ग्रहणम् अशेषाकहरं विदुः पतितस्लकितो भग्नः सन्तुष्टस्तप्त आहतः हरिवृत्यवशेनाः पुमानार्हति यातनां गुरूणां च लघूनां च गुरूणि च लघूनि च प्राय
प्रायश्चित्तानि पापानां ज्ञात्वोक्तादि महर्षिभिः तैस्तान्यक्खादि पूयन्ते तपोदानजपादिभिः न अधर्मजं तद्हृदयं तदपीशाङ्कृसेवयाम् अज्ञानादददाज्ञानात् उत्तमश्लोकनाम यत् सङ्कीर्तितं मखं पुंसो दके देदोदयधानग्रह यदागतं वीर्यतमम् उपयुक्तं यदृच्छया अजानदोऽप्यात्मगुणं कुर्यामन्त्रोऽप्यदाहृदः श्रीशुक उवाच तयेवं सुविनिर्णय्य धर्मं भागवतं नृप तं याम्यपाशा निर्मुच्य विप्रं मृत्योरमुच्मुचन् इति प्रत्युदिता याम्या दूताया त्वायमान्तिके यमराज्ञे यदा सर्वम् आचक्षुरिरन्दम द्विजपाशाद्विनिर्मुक्तो गदवी प्रकृतिं गदः ववन्दे शिरसा विष्णोः किङ्करान् दर्शनोत्सवः तं विवक्षुमभिप्रेत्य महापुरुष किङ्कराः सहसा पश्यतस्तस्य तत्रान्तर्दधिरे नख अजामिळो अपि अधाकर्ण्य दूतानां यमकृष्णयोः धर्मं भागवतं शुद्धं त्रैविध्यं च गुणाश्रयं भक्तिमान् भगवत्याशु महात्म्यश्रवणाधरेः अनुतापो महानासीत् स्मरतो शुभमात्मनः अहो मे परमं कष्टम् अभूदविजितात्मनः येन विप्लाविदं ब्रह्म वृषल्यां जायदात्मनाम् दिग्नां विकर्थितं सद्भिर्दुष्कृतं कुलजञ्जरं हित्वा बालां सतीं योगं सुरापामः सतीमगां वृद्धावनाधौ पितरौ नान्यबन्धु तपस्विनौ अहो मयाधुना त्यक्ता अवृत्तज्ञेन निजवत् शोकं व्यक्तं पदिष्यामि नरके वृषदारुणे धर्मज्ञाकामिनो यत्र विदन्ति यमयातनाकां किमिदं स्वप्न आहोस्मित् साक्षात् दृष्टम् इहाद्भुतं क्वयाता अद्य ये मां वृषगन् पाशपाणयः अदकेते क्वगता सिद्धाः अचत्वारा चारुदर्शनाः व्यमोचयन्नीयमानं बद्ध्वा पाशैरदो भुवः अदाभिमे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यदा मृणयमाणस्य नाशुचैर्वृषलीपतेः वैकुण्ठनाम ग्रहणं जिह्वा वक्तुमिहार्हति क्वचहं कितवप्पाभो ब्रह्मज्ञो निरपत्रपः क्व च नारायणेत्येतद् भगवन्नाम मङ्गलं सोऽहं तदा यदिष्यामि यदच्चित्तेन्द्रियानिलः यदा न भूय आत्मानं वन्दे तमसि मज्जये विमुच्यतिमिमं बन्धम् अविद्या काममर्मजं सर्वभूतः सुहृच्छान्दो मैत्रः करुण आत्मवान् मोजये ग्रस्तमात्मानं योषिन्मयात्ममायया विक्रीडतो ययैवाहं क्रीडामृग इवादमः ममाहम् इति देहादौ हित्वाम् इत्यार्थदीर्घमतिं दास्ये मनो भगवति शुद्धं तत्कीर्तनादिभिः श्रीशुक उवाच इति जातः सुनिर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारम् उपेयाय मुक्तसर्वानुबन्धनः सत्तस्मिन् देवसदन आसीनो योगमाश्रितः प्रत्याहृदेन्द्रियग्रामो युयोजं मन आत्मनि तदो गुणेभ्य आत्मानं वियुज्यात्मसमाधिना युयुजे भगवदात्मनि ब्रह्मण्यनुभवात्मनि यह्युर्पारदधीस्तद्भिरद्राक्षीत् पुरुषान् पुरः उपलभ्योपलब्धान् प्राग्वत् वन्दे शिरसा द्विजः हित्वा कळेबरं तीर्थे गङ्गायां दर्शनादनु सद्यस्वरूपं जगृहे भगवत्पार्श्ववर्तिनां सागं विहाय सा विप्रो महापुरुष किङ्करैः हैमं विमानमारुह्य ययौ यत्र श्रियपदिः एवं स विप्लावित सर्वधर्म दास्यापदिपदितो गर्ह्यकर्मणा निपात्यमानो निरये हतव्रतः सद्यो विमुक्तो भगवन्नाम गृह्णन् नादपरं कर्म निबन्धकृन्दनं मुमुक्षदां तीर्थपदानुकीर्तनात् न युत्पुनः कर्मसु सञ्जते मनो रजस्तमोभ्यां कलिलं तदोऽन्यदां य एवं परमं गुह्यम् इतिहासम् अलापनं शृणुयाद्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं याति नेक्षिदा यमकिङ्गिरैः यद्यप्यमङ्गलो मर्त्यो
विष्णुलोके महीयते म्रियमाणो हरेर्नाम गृणन् पुत्रोपचारितम् अजामिळोऽप्यगाधाम किं पुनः श्रद्धया गृणन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिळोपाख्याने द्वितीयोऽध्यायः. Thank you.